श्रीबटुकभैरवस्तोत्रम् ध्यानम्। ॐ वन्दे बालं स्फटिकसदृशं कुन्तलोल्लासिवक्त्रम् दिव्याकल्पैर्नवमणिमयैः किङ्कणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रम् हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम् स्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसासी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रिस्त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयोडिम्भः शान्तः शान्तजनप्रियः बटुको बटुवेशश्च खड्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगंबरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करः प्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः शर्वापततरणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वशकृद्विषी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीवहि। ॐ श्री बटुकभैरव स्तोत्रम् श्री बटुकभैरव अर्पणमस्तु।